ब्राह्मणो विद्यातस्य देवा सन्वसे सिच्यते रश्मिश्च पतन्यबाहो रात्रे पार्श्वे नक्षत्राणि रूपमस्मेन व्यातम् एकाणीशाणाम् एकाण सर्वलोकमयी खाणम् हरिः ओम् आसो शेषानुचबो न भीमो घना घना शोभश्चनिनां संक्रन्दो निमिष एकवीरः ततगुं सेना यथा कवीन्द्रः संक्रन्दनिना निमिषेण युष्णायतकारेण दुश्चवनेन दुष्णा तदिन्द्रणेन यथा तथा सद्भम्मिधो नरयेषु हस्तेन विष्णासायेषु हस्ते सङ्घे विवसे सागुं तिष्ठता सा यूधगन्ध्रोगणेन सागुं शिष्टशीतसोमपबाहोदरध्वग्रधन्वापते एताभिरस्ताः बृहस्पते परिधीयरथेन रक्षोहामित्रापबाधमानः प्रभृन्तसेना प्रवीणो युधाजन्नः यस्माकमिद्धवेतरतनां बलविज्ञास्तवीर प्रवीरः सुस्मानवासमानुग्रह अभिवीरविजतबाधवजायत्रमिन्द्रहृतमातिष्ठ गोविन्दगोत्रभेदं गोविन्दं वज्रबाहुजन्तमज्जप्रमीणं तमोजसाः एमं गुङ्गजातनो वीरद्भविन्द्रः गुंसकायो वनुसगुङ्गपद्भम् अभिगोत्राणि सहसगामानोदयो वीरसतमिरिन्द्रः दुश्चवनवृतनासाढयस्माकं गुंसेनवतो प्रयस्सो इन्द्रं मासं नेता बृहस्पति दक्षिणा यज्ञः पूरयेतु सोमः देवसेना नाभिभजन्तीनां जयन्तीनां मरुतयन्तपग्रमाः इन्द्रस्य विष्णुवरुणस्य राज्ञः आदित्यानां मरुताः गोंसरद्भग्रमः मनसा भुवनच्चवाना घोषदेवानं जयतामुदस्तावधस्त्वर्यमुग्बानुनायुधस्तस्त्वनामामकारं मनागुंसिः ओदवित्रहन्बाजीनानं बाजिनान्युद्रतानं जयन्तयन्तु घोषाः अस्माकमिन्द्रः सामृत्ते सोधवेजस्माकं या एकवस्तायन्तस्माकं वीरौद्रभन्तस्माकं उदेवावताभेषु आमेषां चिन्तं प्रतिलोभयन्ते गृहान्नागान्नपैः परेः अभिप्रेः निर्दहत्सु सखैरिन्धना मित्रात्मसाहर्षन्ताम् अवासृष्टा परापतसरभ्ये ब्रह्मा सगंसतेः